सवितुः सवितुर्वरेण्यं भर्गो भर्गो वरेण्यं सवितुः सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यो धियो धियो यो नो नो यो धियो धियो यो नः यो नो नो यो नः प्रचोदयात् प्रचोदयात् नो यो नः प्रचोदयात् नः प्रचोदयात् प्रचोदयात् नो नः प्रचोदयात् सवितुर्वरेण्यं वरेण्यं सवितुस्तत्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यं सवितुः सवितुर्वरेण्यं भर्गो भर्गो वरेण्यं सवितुः सवितुर्